ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇಂದು ಚೈತ್ರ ನವರಾತ್ರಿಯ ಅಷ್ಟಮಿ. ಈ ದಿನವು ಎಷ್ಟು ಶಕ್ತಿಶಾಲಿ ಅಂದ್ರೆ ಇವತ್ತು ದುರ್ಗಾತಾಯಿಯ ಈ ಅಪರೂಪದ ಹಾಗೂ ಅದ್ಭುತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ಕೋಟಿ ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ. ಆದ್ರೆ ವಿಪರ್ಯಾಸ ಅಂದ್ರೆ ಈ ದಿನದ ಬಗ್ಗೆ ಮತ್ತು ಈ ದಿನದ ಮಹಾತ್ಮೆಯ ಬಗ್ಗೆ 90% ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವ ಮಂತ್ರದ ಹೆಸರು ಆಪದುನ್ಮೂಲನ ಶ್ರೀ ದುರ್ಗಾ ಮಂತ್ರ. ಈ ಮಂತ್ರ ಆಪತ್ತುಗಳು ಬರುವ ಮೊದಲೇ ಅದನ್ನು ನಾಶ ಮಾಡ್ತದೆ. ತುಂಬಾ ಸಮಯದಿಂದ ಕಷ್ಟ ಅನುಭವಿಸುತ್ತಿದ್ದರೆ ಅದು ಪರಿಹಾರವಾಗ್ತದೆ, ದುರ್ಗತಿ ನಾಶ ಮಾಡ್ತದೆ. ಭಯದ ಪರಿಸ್ಥಿತಿ ಇದ್ರೆ ಅದನ್ನು ದೂರ ಮಾಡ್ತದೆ, ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಮತ್ತು ರಾಹುದಶೆಯ ದುಷ್ಪ್ರಭಾವದಿಂದ ಮುಕ್ತಿ ಕೊಡ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಚೈತ್ರ ನವರಾತ್ರಿಯಂದು ಯಾವ ದೇವರನ್ನು ಪೂಜಿಸಬೇಕು ಅಂತ ತಿಳ್ಕೊಳ್ಳುವ. ಚೈತ್ರ ನವರಾತ್ರಿಯ ಮೊದಲನೇ 3 ದಿನ ದುರ್ಗಾ ತಾಯಿಯನ್ನು ಪೂಜಿಸಬೇಕು, ನಂತರದ 3 ದಿನ ಲಕ್ಷ್ಮೀ ತಾಯಿಯನ್ನು ಪೂಜಿಸಬೇಕು ಮತ್ತು ಕೊನೆಯ 3 ದಿನ ಸರಸ್ವತಿ ತಾಯಿಯನ್ನು ಪೂಜಿಸಬೇಕು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಚೈತ್ರ ನವರಾತ್ರಿಯಂದು ಯಾರನ್ನು ಪೂಜಿಸಬೇಕು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಎಲ್ಲರನ್ನು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು BHM Shivabasayya. Shivabasayya ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ತಲಾ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಚೈತ್ರ ನವರಾತ್ರಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ಮಾಸನವರಾತ್ರಿ, ಬಿ ಪಕ್ಷನವರಾತ್ರಿ, ಸಿ ಗುಪ್ತನವರಾತ್ರಿ, ಡಿ ಸಂವತ್ಸರ ನವರಾತ್ರಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚೈತ್ರ ನವರಾತ್ರಿ ಅಷ್ಟಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ದುರ್ಗಾ ತಾಯಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ ವಿಪುಲ ಭಯದ ಕಾಲಾಹಿತಾಕ್ಷ ಪ್ರಭಾವಂ. ದೌರ್ಗಂ ದೌರ್ಗತ್ಯ ಘೋರಾತಪತು ಹಿನಕರ ಪ್ರಖ್ಯಮಂ ಹೋ ಗಜೇಂದ್ರ ಶ್ರೇಣಿ ಪಂಚಾಸ್ಯ ದೇಶ್ಯಂ. श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहितार्क्ष्यप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देशं। श्रेणी पञ्चास्य देशं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्रश्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्यघोरातपतु हि नकरप्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं। श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयद कालाहिताक्ष प्रभावम्। दौर्गं दौर्गत्य घोरातपतु हि नकर प्रख्यमं हो गजेन्द्र श्रेणी पञ्चास्य देश्यं श्रेणी पञ्चास्य देश्यं विपुलभयदकालाहिताक्षप्रभावम्।